अस्मद्गुरुभ्यो नमः। अस्मत्परमगुरुभ्यो नमः। अस्मत्सर्वगुरुभ्यो नमः। श्रीमते रामानुजाय नमः। अस्मद्गुरुपरम्परायै नमो नमः। श्रीशैलेशदयापात्रं धीभक्त्यादिगुणार्णवं यतीन्द्रप्रवणं वन्दे रम्यजामातरं मुनिम्। यो नित्यमच्युतपदाम्बुजयुग्मरुक्मव्यामोहतस्तदितराणि तृणाय मेने अस्मद्गुरोर्भगवतोऽस्य दयैकसिन्धोः रामानुजस्य चरणौ शरणं प्रपद्ये। अशेषचिदचिद्वस्तुशेषिणे शेषशायिने निर्मलानन्तकल्याणनिधये विष्णवे नमः। परं ब्रह्मैवाज्ञं भ्रमपरिगतं संसरति तत्परोपाध्यालीढं विवशमशुभस्यास्पदमिति श्रुतिन्यायापेतं जगति विततं मोहनमिदं तमो येनापास्तं स हि विजयते यामुनमुनिः। श्रीमद्वेदार्थसङ्ग्रहे क्रमप्राप्तः 62तमः वर्गः। तत्र कार्यान्वितत्वेपि सिद्धब्रह्म उपासनम् इत्याकारकं सेत्स्यत्येव संभवत्येव। यद्यपि सिद्धपरवाक्यानां प्रामाण्यं वर्तते एव, कार्यपरत्वे तु अस्मत्कृते विरोधो नास्ति। कार्यपरत्वमेव इति तु न अवधारणीयं। विनैव कार्यपरत्वे बोधनशक्तिः बहुत्र वाक्येषु पदेषु अस्माभिः अनुभूतः एव। तथापि हठात् एवमेव भवितव्यम् इत्येवं रूपेण बहुशः उपपादनं कर्तुं प्रयत्नं कुर्वन्ति। तर्हि तथापि उपासनरूपकार्यपरत्वं तु अस्त्येव इति तुष्यतु दुर्जनन्यायेनापि एकं समाधानं प्रदाय अग्रेसरन्ति। तदत्र एतत् प्रतिपादकग्रन्थभागस्य पारायणम् अपि च कार्यार्थे एव व्युत्पत्तिरस्तु वेदान्तवाक्यानि उपासनविषयककार्याधिकृतविशेषणभूतफलत्वेन दुःख देशविशेषरूपस्वर्गादिवत् रात्रिसत्रप्रतिष्ठावत् शतयातनासाध्यसाधनाभाववच्च कार्योपयोगितयैव सर्वं बोधयन्ति। तथा हि ब्रह्मविदाप्नोति परम् इत्यत्र ब्रह्मोपासनविषयककार्याधिकृतविशेषणभूतफलत्वेन ब्रह्मप्राप्तिः श्रूयते। परप्राप्तिकामो ब्रह्मविद्यात् इति। अत्र प्राप्यतया प्रतीयमानं ब्रह्मस्वरूपं तद्विशेषणं च सर्वं कार्योपयोगितयैव सिद्धं भवति। तदन्तर्गतमेव जगत्सृष्टृत्वं, संभर्तृत्वम्, आधारत्वम्, अन्तरात्मत्वम् इत्याद्युक्तमनुक्तं च सर्वमिति न किञ्चिदनुपपन्नम्। ब्रह्मविदाप्नोति परम्। अपि च कार्यार्थे एव व्युत्पत्तिरस्तु। व्युत्पत्तिः कार्यार्थे एव।
कार्यरूप अर्थबोधनशक्तमेव पदम् कार्यान्वयः अस्ति चेदेव पदस्य बोधः पदस्य बोधकत्वमेव कार्यान्वितत्वेन रूपेणैव किं कार्यं स्वर्गादि साध्य साधक रूपं यत् अग्निहोत्रादिकं तदेव कार्यं यज्ञयागादिरूपं कार्यम् अनुष्ठानरूपं कार्यम् इति कर्तव्यतारूपं कार्यम् कार्यान्वयः अस्ति चेदेव व्युत्पत्तिः अतः सर्वोऽपि साध्यः इति यद्यपि सिद्धं ब्रह्म तथापि तस्य साध्यता उपासनरूपकार्येण तु अस्ति एव अस्तु कार्यार्थे एव व्युत्पत्तिः कार्यार्थे एव इति अवधारणमस्ति खलु तादृश अवधारणरूपेणैव अन्वयः अस्तु कामम् तत्र वेदान्तवाक्यानामपि एकस्मिन् कार्ये अन्वयः अस्त्येव तत्कार्यम् उपासनरूपं कार्यम् उपासनादिरूपं कार्यं तदग्रे उपपादयिष्ये उपासनविषयककार्याधिकृतविशेषणभूतफलत्वेन ब्रह्म उपासनरूपकार्ये अधिकृतं ब्रह्मविषयक उपासनं भवति चेदेव तत्प्राप्तिः भवति तदेव ब्रह्मविदाप्नोति परम् इति वाक्यं वदति ब्रह्मवित् परम् आप्नोति यः ब्रह्म जानाति उपासते वेदनम् अत्र उपासनपरम् यः ब्रह्म उपासते सः ब्रह्म प्राप्नोति ब्रह्मप्राप्तिः कथमित्येत् यथा स्वर्गप्राप्तिः तथा स्वर्गः कः देशविशेषः इन्द्रादिलोकरूपः यत्र दुःखसम्बन्धः एव नास्ति तादृशसुखं दुःख असम्भिन्नसुखरूपं स्वर्गं देशविशेषं प्राप्नोति केन अग्निहोत्रादिना यज्ञेन कार्यसमुदयेन कार्येण उपासनविषयककार्याधिकृतविशेषणभूतफलत्वेन उपासनरूपकार्याधिकृतविशेषणं तत् तत्फलत्वेन रूपेण ब्रह्मवित् इति चेत् उपासनेन ब्रह्म अधिगम्य उपासनेन उपासनरूपकार्येण ब्रह्म जानाति ब्रह्म अवगच्छति ब्रह्म साक्षात्कारं प्राप्नोति अतः तत्कृते तस्य प्राप्तिः भवति कस्य परमपुरुषस्य ब्रह्मतत्त्वस्य यं जानाति तमेव प्राप्नोति परमपुरुषमेव प्राप्नोति दुःख असंभिन्न देशविशेषरूप स्वर्गादिवत् दृष्टान्तं दर्शयति रात्रिसत्रप्रतिष्ठावत् सत्रं यागः अहोरात्रं करोति
तत्र अनेक दुःखादिकम् अनुभुङ्क्ते यातनादिकं निद्रादिकं न भवति बुभुक्षादिकं निखिलमपि सः नियन्त्रणं करोति जप तपादिकं कायक्लेशादिकम् अनुतिष्ठति तत्तु एतत् सर्वमपि अस्मिन् लोके यदा च स्वर्गं प्राप्नोति तत्र तु किमपि यातनादिकं न भवति किमपि क्लेशादिकं न भवति तत्सर्वमपि साध्यं साधयितुमेव विद्यमानं साधनादिकं किं जपतपादिकं निखिलमपि अग्निहोत्रादिकं सः यागोपि एकः यागः न विभिन्नयागैः विशिष्टः सः अंगोपांगैः निखिलैः विशिष्टः कश्चन यागसमुदयः होमसमुदयः त्यागसमुदयः अपगोरणशतयातना साध्य साधन भाववच्च साध्य साधन भावः एकं साध्यमस्ति चेत् तत्कृते साधनमपेक्षितं साधनमित्याकारकं तु एकं न भवति अनेकं भवति साध्यसाधनभावेनैव सर्वं प्राप्यते एवं स्वर्गादिकं प्राप्तव्यं चेदपि तदर्थमपि अनेकानि साधनानि अतः तानि साधनानि सर्वाण्यपि कार्यस्य साध्यस्य स्वर्गस्य दुःख असंभिन्न रूप स्वर्गस्य उपयोगितया साधन भावत्वम् एतत् सर्वं वर्तते चेदेव तदा आप्नोति एवं परमपुरुषम् उपासन रूप कार्य साध्यत्वेन कार्येण प्राप्यत्वेन रूपेण अवगच्छति केवलम् एतद्विषयकम् उपासनमित्येव न उपासनार्थम् अपेक्षितं परमपुरुषगतम् अनेक विशेषणादि विशिष्टं तं येषः विजानीयात् सगुणं साकारम् अनेक विशेषण विशिष्टम अखिल कल्याण गुणाकरम हेय प्रत्यनीकंच तम जानीयात् सर्व कारण कारणम इति तम जानीयात् केवलं जानीयादिति न उपासीत जगत् सृष्टि कर्तृत्वेन रूपेण जगद् रक्षण भार निर्वाहकत्वेन रूपेण जगत् संहार कर्तृत्वेन रूपेण निखिल जगन् नियमन कर्तृत्वेन रूपेण समस्त जगद अंतर्यामित्वेन रूपेण अनेक कल्याण गुण गण विशिष्टत्वेन रूपेण तं परमपुरुषं येषः उपासकः उपासनं करोति चेदेव खलु सः प्राप्यो भवति साकारं सगुणं एषः उपासते अतः साकारं सगुणं तं परमपुरुषं एषः अधिगच्छति अतः अनेक विशेषण विशिष्टत्वेन रूपेण परमपुरुषस्य यत् ज्ञानम् उपासनं तद्रूपं यत् कार्यं तत्कार्ये अन्वयः भवति चेदेव तस्य परमपुरुषस्य तादृशस्य प्राप्तिः भवति
अतः तत्प्राप्त्यर्थम् उपासनादिकार्यान्वितत्वेन रूपेण परमपुरुषं विजानीयात्। उपासीत अनेक विशेषण विशिष्टत्वेन रूपेण। सः स्पष्टयति तथा हि यथा कार्योपयोगितया एव सर्वं बोधयन्ति साध्यसाधनत्वेन रूपेण एवं उपासनरूपकार्य उपयोगित्वेन रूपेण परमपुरुषगतजगत्सृष्टृत्वं संहर्तृत्वं कारणत्वं अनेक गुणगण विशिष्टत्वं समस्त कल्याण गुणाकरत्वं हेय प्रत्यनीकत्वं सर्वमपि कार्यस्य उपयोगित्वेन रूपेण भवति। अतः स्पष्टयन्ति ब्रह्मविदाप्नोति परमित्याकारकं वाक्यमेव तादृशं ब्रह्म उपासीता इत्येव उपपादयति। ब्रह्मवित् आप्नोति परम् इत्यत्र ब्रह्मोपासनविषयककार्यं तदधिकृतविशेषणभूतफलत्वेन यः तादृश उपासने अधिकृतः सः तत्फलत्वेन रूपेण उपासनं कुर्वन् तमेव अवाप्नोति। ब्रह्मप्राप्तिः एव तत्कृते श्रूयते। आप्नोति कं परं कः यः ब्रह्मवित् ब्रह्मवेदनं करोति ब्रह्मवेदनं ब्रह्म वेत्ति ब्रह्म उपास्ते। नाम कोऽर्थः परमपुरुषप्राप्तिकामः परमपुरुषं विद्यात् इत्यर्थः। विधिरेव अत्रापि ब्रह्म जानातु ब्रह्म प्राप्नोति। यावत्पर्यन्तं तदवगमनं न भवति तज्ज्ञानं तदुपासनं तदनुसन्धानं तदाराधनं न भवति तावत्पर्यन्तं तत्प्राप्तिः न भवति। अतः साध्यत्वेन रूपेण भवताम् आग्रहः वर्तते चेदपि अत्र उपासनरूपकार्यसाध्यत्वेन रूपेण परमपुरुषस्य प्राप्तिः यथा अग्निहोत्रादि कार्यसमुदयेन दुःख असंभिन्न स्वर्गप्राप्तिः तत्र अन्यान्यपि साधनानि बहूनि साधनरूपेण भवन्ति तथा अत्रापि परमपुरुषविशेषणरूपेण विद्यमान जगत्सृष्टृत्वं संहर्तृत्वं रक्षकत्वं हेयप्रत्यनीकत्वं कल्याणगुणाकरत्वं एतत् सर्वमपि साधनरूपेण भवन्ति। एतादृश अनेक विशेषण विशिष्टत्वेन रूपेण साकाररूपेण दिव्यमंगल विग्रह विशिष्टत्वेन रूपेण परव्यूह विभव अंतर्याम्यादि अनेक स्वरूप विशिष्टत्वेन रूपेण विद्यमानं परमपुरुषं येषः विजानाति उपासते आराधनं करोति तेन तत्तादृशमेव तं परमपुरुषं अवाप्नोति अधिगच्छति इति तु वक्तुं शक्यते एव। कदाचित् ये परम आग्रहं कुर्वन्ति तेषां मार्गे अपि गत्वा समाधानादिकम् उपपादनीयमापतत्। अन्ततो गत्वा
उद्देशः एष एव। कथमपि सर्वोऽपि परमपुरुषस्य उपासकः भवेत्, अनुसन्धाता भवेत्, तं जानीयात्, तम् उपासीत। अतएव तन्मार्गे एव गत्वा पूर्वमीमांसकैः उच्यमान यज्ञयागादि सहस्रं यद्वर्तते तत्सर्वमपि परमपुरुषस्य आराधनरूपमेव। क्रियाकलापादिना साध्यः सः परमपुरुषः। अतः साध्यं ब्रह्म तत्र आराध्यते, सिद्धं ब्रह्म तत्र अत्र आराध्यते इत्येवं रूपेणापि विभज्य अस्मत्कृते ब्रह्मोपासनविधानम् अनुगृह्णन्ति अस्मदाचार्यपरम्परायां भगवद्रामानुजाचार्याः। पश्यन्तु, अत्र प्राप्यतया प्रतीयमानं ब्रह्मस्वरूपं तद्विशेषणञ्च सर्वं कार्योपयोगितया एव सिद्धं भवति। उपासनं ब्रह्मस्वरूपं प्राप्यं तद्विशेषणभूतं यद्वर्तते तत्सर्वमपि कार्यस्य कृते उपयोगी, उपासनरूपकार्यस्य कृते उपयोगी। तदानीमेव उपासनं शक्यं यदा च तद्गतम् अनेक विशेषणादिकम् अनुसन्धानार्हं भवति। विशेषणरहितं ब्रह्मस्वरूपम् उपास्यमेव न भवितुमर्हति। कस्य ध्यानं करोति? ध्यानं तु तद्गतस्य विशेषणस्यैव खलु भवति। यस्य कस्यापि अनुसन्धानं शून्यरूपेण विद्यमानस्य भवितुमेव नार्हति। अतः इदं ब्रह्मस्वरूपं ब्रह्मस्वरूपे विद्यमानञ्च अनेकविशेषणं तत्सर्वमपि उपासनस्य कृते, उपासनकार्यस्य कृते उपयोगितया भवन्ति। यथा स्वर्गसाधनभूत अग्निहोत्रस्य कृते अनेक साधनानि कार्याणि विभिन्नानि इति कर्तव्यतारूपेण विद्यमानानि अपि उपयोगितया भवन्ति, तथा सर्वं कार्योपयोगितयैव सिद्धं भवति। कार्योपयोगित्वेन विद्यमानम् अन्यत् किम् इति चेत् तदन्तर्गतमेव जगत्संहर्षस्तृत्वं, संहर्तृत्वम्, आधारत्वम्, अन्तरात्मत्वम्, एतत् सर्वं परमपुरुषं ध्यायिता इति चेत् कथम्? अन्तः प्रविश्य शास्ताजनानाम्, अन्तः प्रविष्टः शास्ताजनानां सर्वस्य चिदचिदात्मकस्य अस्य प्रपञ्चस्य अन्तः प्रविश्य सर्वस्यापि शासनमपि करोति, नियमनमपि करोति इत्याकारक विशेषण विशिष्टत्वेन रूपेण तस्य उपासनं कुर्वीत। कृतेन तेन उपासनेन, अनुसन्धानेन, आराधनेन, भक्तिरूपापन्नेन, शरणागति पुरस्कृतेन सः प्राप्यो भवति। तत्प्राप्तिरूपं फलं, तदर्थं तदुपासनम्। उपासन उपयोगित्वेन रूपेण अनेक विशेषण वैशिष्ट्यम्। अतः यथा कथमपि निर्विशेषं ब्रह्म इति सिद्धमेव न भवति, तस्य तु उपासनमपि न शक्यं भवति। अतः
स्पष्टयन्ति। अतः इत्याद्युक्तम् अनुक्तं सर्वमपि यद्यद् विशेषणम् अनुक्तं तत् सर्वमपि अस्माभिः इत्याद्युक्तम् अनुक्तं च सर्वं सर्वं विशेषणम् अत्र उपयोगित्वेन रूपेण अनुसन्धेयम्। अतः अस्मत्कृते भवताम् आग्रहकरणेनापि अनुपपत्तिस्तु नास्त्येव, तथापि भवतां योऽयम् आग्रहः वर्तते कार्ये एव इति, एवं तु अवधारणादिकं तु न कर्तव्यम् इति पूर्वोक्त अभिप्रायस्य विरोधः तु अस्त्येव। सत्यपि विरोधे एकं समाधानं तत्पक्षमेव प्रविश्य उपपादयन्ति, तदपि दुर्जनाः यद्यपि तथापि तुष्यन्तु नाम इति तन्मार्गं तत्पथं तत्पक्षमेव प्रविश्य तत्पक्ष आनुगुण्येनापि अस्मन्मते विद्यमानाम् अनुपपत्तिं प्रदर्शयन्ति। न किञ्चित् अनुपपन्नम् अस्मत्कृते। अवधारणं कुर्वन्ति चेदपि अस्मत्कृते विरोधो नास्ति इत्यभिप्रायः। इति न किञ्चिदनुपपन्नम्। तदपि कथम् इतोपि स्पष्टरूपेण उपपादयन्ति। यथा भवत्कृते मंत्रार्थवादादि वाक्यानां प्रामाण्यं तथा अर्थवादः स्तुतिर्भवति, स्तोत्रं भवति, देवतास्तुतिः, कार्यस्तुतिः, एवं रूपेण मंत्रः तत्रापि देवता विशेषस्य वा अन्यस्य वा आहुतिप्रदानार्थं वा अन्यद्वा तत्र भवति। तस्यापि यथा कार्ये अन्वयः क्रियते तथा एतद्गत परमपुरुषगत विशेषणानां कार्योपयोगित्वं, सृष्टृत्वं, सम्मर्तृत्वं, जगत्कारणत्वं, सर्वकारणत्वं, हे एवं तु वक्तुं शक्यते हेयप्रत्यनीकत्वं, समस्तकल्याणगुणाकरत्वम्। एतत् सर्वमपि कार्यस्य उपयोगी। यथा मंत्रवाक्यम् अर्थवादवाक्यादिकं निखिलमपि तद्वाक्योक्तमपि अर्थतत्त्वं विधिवाक्येन उपपादित अग्निहोत्रादि याग उपयोगित्वेन रूपेण अंगीक्रियते तथा स्पष्टयन्ति। एवञ्च सति मन्त्रार्थवादगता ह्यविरुद्धा अपूर्वाश्चार्थाः सर्वे विधिविशेषतयैव सिद्धा भवन्ति। यथोक्तं द्रविडभाष्ये ऋणं हि मयि जायते इति श्रुतेः इत्युपक्रम्य यद्यप्यवदानस्तुतिपरं वाक्यं तथापि नासता स्तुतिरुपपद्यते इति एतदुक्तं भवति। सर्वो ह्यर्थवादभागो देवताराधनभूतज्ञागादेः सांगस्य आराध्य देवतायाश्च
अदृष्टरूपान् गुणान् सहस्रशो वदन् सहस्रशः कर्मणि प्राशस्त्य बुद्धिम् उत्पादयति तेषामसद्भावे प्राशस्त्य बुद्धिरेव न स्यादिति कर्मणि प्राशस्त्य बुद्ध्यर्थगुणसद्भावमेव बोधयतीति अनयैव दिशा सर्वे मन्त्रार्थवादावगता ह्यर्था सिद्धाः। मंत्रवाक्यम अर्थवादवाक्यम इत्यादिकं निखिलमपि उपपाद्यमानस्य तस्य फलस्य साध्यस्य प्राशस्त्यं प्रतिपादयन्ति। लोके स्तुतिरपि एवमेव खलु। यस्य कस्यापि स्तुतिं कुर्वन्ति इति चेत् तदीय प्राशस्त्य प्रतिपादनमेव भवति। तदीय प्रशस्तता प्रतिपादनेन सर्वे तस्मिन् रताः भवन्ति, अनुगच्छन्ति। अध्यापकस्य प्राशस्त्य प्रतिपादनेन छात्राः आकृष्टाः भवन्ति। गुरोः पीठाधिपतेः प्राशस्त्य प्रतिपादनेन शिष्याः आकृष्टाः भवन्ति बहुशः, अधिकादधिका। परमपुरुषस्य मन्दिरस्य ग्रामस्य राज्यस्य राष्ट्रस्य स्तुत्या प्राशस्त्य प्रतिपादनेन सर्वे तद् राज्य विषये, राष्ट्र विषये, ग्राम विषये, मंदिर विषये, स्थान विषये, नदी विषये आकृष्टाः भवन्ति। विना प्राशस्त्य प्रतिपादनं गंगायाम् जनाः आकृष्टाः अपि न भवन्ति। पाप विधवनं भवत्येव इत्याकारक अर्थतत्व प्रतिपादनार्थं यावन्ति स्तोत्राणि वर्तन्ते तेषां बहूनां स्तोत्राणाम् उच्चारण अनुच्चारण पुरस्सरं गृहीत्वा कंठस्थं कृत्वा वारं वारं गानादिकं कुर्वन्ति। तेनैव गंगायाः प्राशस्त्यम् उद्गीतं भवति, उपपादितं भवति। तेन आकृष्टाः जनाः देश विदेशेभ्यः सर्वेभ्यः सर्वाभ्यः दिग्भ्यः जनाः गच्छन्ति, गंगां गच्छन्ति। स्नान तर्पणादिकं निखिलं च कुर्वन्ति। प्रयागराज गच्छन्ति। यावत्पर्यन्तं प्राशस्त्य प्रतिपादनं न भवति तावत्पर्यन्तं तद्विषयक आकर्षणं न भवति। अतः श्रुतौ अपि बहुत्र यज्ञयागादीनां बहूनां द्रव्याणां देवतादीनां च स्तुतिर्भवति। तदेव अर्थवादवाक्यम् इत्युच्यते। अर्थवादवाक्यमपि यद्यपि तद्वाक्यं साध्यम् अग्नि स्वर्गादिकं न प्रतिपादयति। स्वर्गादिगत प्राशस्त्य प्रतिपादनेन तेषां वाक्यानां प्रामाण्यम्। यथा स्वर्गगत प्राशस्त्य प्रतिपादनम्, इंद्रगत प्राशस्त्य प्रतिपादनम्, देवतागत प्राशस्त्य प्रतिपादनम्, द्रव्यगत प्राशस्त्य प्रतिपादनम्, तेन तत्तद्द्रव्यमेव संगृह्य कथमपि तद्यागादिकं निर्वहन्ति।
यस्साज्य समिद्भिर्यजते सवांछित फलमवाप्नोति। होमादिकं सर्वे कुर्वन्ति, तदर्थम् आज्य रूपस्य द्रव्यस्यापि उपयोगं कुर्वन्ति। परन्तु यदा साज्य समिध उपयोगः भवति द्रव्यरूपेण, तदानीं वाञ्छितस्य फलस्य अवाप्तिः इत्येवं रूपेण भवति। तदानीं केवलाज्येन हवनं न करोति। यथा कथमपि इतस्ततः अन्विष्य देशात् देशान्तरात् वा समित् संग्रहं कृत्वा तत्समित् आज्येन सह संयोज्य गायत्री यज्ञादिकं कुर्वन्ति। वयं तु आलोकयामः। अतः प्राशस्त्य प्रतिपादनेन, स्तुति प्रतिपादनेन स्तुत्या आकर्षणं जायते। आकृष्टाः तत्र अन्विताः भवन्ति। निश्चित फल आकर्षणेनैव खलु तत्तत् कर्मणि रताः भवन्ति। दुःख असंभिन्नं सुखम्, इंद्रलोकसुखं, स्वर्गसुखं, तस्य अवाप्तिः एतादृशद्रव्यादीनाम् उपयोगपुरस्सरम् ईदृशक्रमेण करोति चेत् अवाप्नोति इति भवति चेत् तदानीं तदेव करोति। एतस्यैव मन्त्रस्य उपयोगः कार्यः, तदानीमेव स्वर्गप्राप्तिः नाम दुःखासंभिन्नसुखप्राप्तिः, तदानीं तन्मन्त्रस्यैव प्रयोगः भवति। यद्यपि मंत्रवाक्यम अर्थवादवाक्यम वा साक्षात् साध्येन कार्येण सह संबंधं न प्राप्नोति, तथापि कार्यप्राशस्त्य प्रतिपादनमुखेन तेषां प्रामाण्यं तथा ब्रह्मगतविशेषणादीनां प्रतिपादनेनैव ब्रह्मणि आकृष्टाः भवन्ति, ब्रह्मोपासनं ब्रह्मस्वरूप अनुसन्धानं कुर्वन्ति। जगत सृष्टिकर्ता, जगत रक्षणकर्ता, सर्व कारण कारणम, अयम हेय प्रत्यनीकः, समस्त कल्याण गुणाकरः, उदारः, वत्सलः, बन्धुः, आपद्बन्धुः इत्याद्यनेक प्राशस्त्य प्रतिपादन मुखेन एतेषां वाक्यानां च सर्वेषां वाक्यानां प्रामाण्यम्। यत् कार्यं विधत्ते तदेव प्रमाणम् इति भवन्तः अपि न वदन्ति। तदानीम् अग्निहोत्रं जुहुयात् स्वर्गकामः तदेव वाक्यं प्रमाणम्। अग्निहोत्र स्तुतिपरकं वाक्यं वा इंद्रादि देवता स्तुतिपरकं वाक्यं वा प्रमाणमेव न भवेत्। मंत्रवाक्यमपि प्रमाणं न भवेत्, यतोहि मंत्रवाक्ये साक्षात् कार्ये अन्वयो नास्ति। यथा मंत्रवाक्यस्य अर्थवादवाक्यस्य च प्रामाण्यं भवद्भिः साध्यस्य स्तुतिपरकत्वेन उपपाद्यते। साध्यस्य स्वर्गादेः स्तुतिपरकत्वेन रूपेण प्राप्यते, उपपाद्यते। तद्वत् परमपुरुषविशेषण प्रतिपादनवाक्यानामपि एतेषां सर्वेषां प्रामाण्यम्। अतः श्रुत्युक्तम् एकमपि वाक्यं निरर्थकं नास्ति, अप्रमाणं नास्ति। यथा भवतां तद्वाक्यादिकं स्तुतिपरकम् अर्थवादवाक्यादिकं मंत्रवाक्यादिकं प्रमाणं विधिवाक्यमेव प्रमाणमिति न, तथा
परमपुरुष उपासनपरकं वाक्यम् उपासनार्थं विद्यमानस्य उपास्यस्य तस्य परमपुरुषस्य अनेक विशेषण वैशिष्ट्य प्रतिपादकं निखिलमपि वाक्यं तत्प्राशस्त्य प्रतिपादकं वाक्यं निखिलमपि वाक्यं प्रमाणमेव। संपूर्णः वेदान्तभागः परमपुरुषप्रतिपादकत्वेन रूपेण प्रमाणम्। यथा विधिवाक्येन सह मन्त्रवाक्यमर्थवादवाक्यादिकमपि निखिलमपि भवत्कृते साध्यस्य अग्निहोत्रादेः प्राशस्त्यप्रतिपादनमुखेन प्रामाण्यं तथा इमम् अर्थमत्र संगृह्य उपपादयन्ति। पश्यन्तु पंक्तिम्। मंत्रार्थवादगताः हि अविरुद्धाः अपूर्व आश्चर्यार्थाः। मंत्रवाक्ये अर्थवादवाक्ये च पूर्वं प्राप्ताः ये न भवन्ति तत्तादृशाः अर्थाः उपपाद्यन्ते। अपूर्वाश्च अर्थाः सर्वेपि विधिशेषतया एव प्रामाण्यम्। विधिवाक्यमेव प्रमाणं, विधिशेषत्वेन रूपेण अर्थवादवाक्यमपि प्रमाणं, मन्त्रवाक्यमपि प्रमाणं। तदर्थम् उदाहरणं दर्शयति। यथोक्तं द्रविडभाष्ये ऋणं हि वै जायते इति श्रुतेः इत्युपक्रम्य यद्यप्यवदानस्तुतिपरं वाक्यं तथापि नासतास्तुतिरुपपद्यते। यद्यप्यवदानस्तुतिपरं वाक्यं तथापि नासतास्तुतिरुपपद्यते। अग्निहोत्रार्थं विद्यमानं पिष्टरूपं हविर्द्रव्यं तस्य पिष्टस्य निर्माणं कुर्वन्ति। तदपि अवदानादिना सिद्धं न किमस्ति तत् व्रीह्यादिकं तस्य कुट्टनादिकं कृत्वा तुषविमोकादिकं कृत्वा तद्धान्यम् उपादाय तस्य अग्नौ पात्रे संस्थाप्य पक्वं कृत्वा तत् हविर्द्रव्यं सिद्धमभूत्। सिद्धस्य हविर्द्रव्यस्य एकत्र पत्रे वा पात्रे वा स्थापयन्ति। स्थापितस्य तस्य हविर्द्रव्यस्य अवदानं कुर्वन्ति, विभागं कुर्वन्ति। विभज्य तस्य आदिमभागः पश्चाद्भागः इत्यादिरूपेण विभागं कुर्वन्ति। अस्माभिः श्रुतमपि बहुत्र प्रयोगादिषु तत्र गृह्यप्रयोगेपि दृष्टम्। पुरस्तात् हविरादाय पश्चात् हविरादाय पुरस्तादवद्यति पश्चादवद्यति इत्यादिरूपेणापि श्रूयते। हविर्मध्यात् द्विरभिधाय द्विरभिगाय अभिगार्य इति वदति। अविषः मध्यभागात् द्विवारं स्वीकर्तव्यम्। अविषः आदिमभागात् नाम आदिमभागः मध्यभागः पश्चाद्भागः इति तत्र विभागो भवति। विभज्य अवदानं कृत्वा यदि हविर्द्रव्यस्य स्वीकारं न करोति तदानीं ऋणं हि जायते।
नाम ऋणं कडन्वरं ऋणमेव भवति तस्य जीवने अधिकादधिकम्। अतः हविषः प्रदानमपि यथा प्रोक्तं तथा विभज्यैव स्वीकर्तव्यम्। तत्र ऋणं हि जायते इति वाक्यं यदस्ति तत् यत् हविषः अवदानं क्रियते तस्य स्तुतिं करोति। तत् अवदानस्तुतिवाक्यं तत्, परन्तु अवदानस्तुतिवाक्यम् अस्मान् अवदानकार्यविषये जाग्रतं करोति। कथमपि अवधार्यैव हविषः स्वीकारः कार्यः प्रक्षेपार्थम् इति। एतत् हविषः अवदानस्तुतिपरं वाक्यमपि प्रमाणम्। यद्यपि तस्य कार्ये अन्वयो नास्ति, स्वर्गरूपकार्ये साध्ये कार्ये अन्वयो नास्ति, परन्तु अवदानकार्ये अन्वयोऽस्ति। विना अवदानं द्रव्य स्वीकारः न कार्यः। तत्तादृशकार्ये अस्मान् योजयितुम् इदं स्तुतिपरं वाक्यम् अस्मत्कृते उपयोगाय भवति। ऋणं हि वै जायते इति श्रुतिः यदि न स्यात् तर्हि वयम् अवदानविषयकार्ये जाग्रताः न भवामः। अवदान किया या नहीं किया क्या फर्क पड़ेगा, आगे पीछे कहाँ से भी तो ले लो ना, कस्मात् वा स्वीकृत्य होमं तु करोतु न इत्येवं रूपेण कुर्मः। ऋणं वै जायते इति यदा उक्तं तदानीं विना अवदानं वयं हविस्वीकारमेव न कुर्मः। विभज्यैव व्यवस्थितरीत्यैव यथा तत्र प्रतिपादितं तथैव हविषः मध्यभागादुक्तं चेत् हविषः मध्यभागात्, हविषः अग्रभागादुक्तं चेत् अग्रभागात्, हविषः पश्चाद्भागादुक्तं चेत् पश्चाद्भागात् इत्येव कुर्मः। अतः स्पष्टयन्ति एतदुक्तं भवति सर्वो ह्यर्थवादभागः। एवं रूपेण सर्वोऽपि अर्थवादभागः देवताराधनभूतयागादेः स्तुतिः, यागस्य स्तुतिः, देवतायाः स्तुतिः, द्रव्यस्य स्तुतिः, द्रव्यविषयक अवदानरूपकार्यस्य स्तुतिः इदानीम् अभूत्। यागादेः साङ्गस्य आराध्य देवतायाश्च अदृष्टरूपान् सहस्रशः गुणान् द्रष्टुं न शक्यते, तादृशान् गुणान् उपपादयन्ति। अवदानं कृत्वा अग्रभागात् स्वीकरोतु, पश्चाद्भागात् स्वीकरोतु, अन्यथा ऋणं भवति। तादृश अदृष्टरूप ऋणप्राप्तिरूपं कार्यम् अर्थं तदुपपाद्य अस्मान् तत्कार्ये योजयति। अतः एतदर्थवादवाक्यमपि यद्यपि साक्षात् अग्निहोत्रादियागे अन्वयं न प्राप्नोति, तथापि यागोपयोगी द्रव्यं यद्वर्तते हविः तदवदानमुखेन यागोपयोगी भवति। अतः उपयोगित्वेन रूपेण तस्य प्रामाण्यम् अस्त्येव। एवं परमपुरुषगतविशेषणानामपि उपासनुरूपकार्योपयोगित्वं तत्
तादृश परमपुरुषगत अनेक विशेषण उपपादन वाक्यान्यपि सर्वाण्यपि वेदान्तवाक्यानि परंपरया उपासन रूप कार्यान्वयं प्राप्यैव प्रमाण रूपाणि भवन्ति इति कृत्वा उपासन रूप कार्यान्वयित्वेन रूपेण परमपुरुषगत गुणाद्युपपादक वाक्यानामपि सर्वेषामपि वाक्यानां प्रामाण्यम् अदृष्टरूपान् गुणान् सहस्रशः वदन् सहस्रशः कर्मणि प्राशस्त्य बुद्धिमुत्पादयति। सहस्रशः गुणान् वदति तत्र सहस्र अंशरूपेण अधिकादधिकरूपेण तस्मिन् प्राशस्त्य बुद्धिः उदेति। हम भी बोलते ही वेद इतिहास पुराणों में इतना बोला है, हमने इतना प्राशस्त्य बोला है, एतावत् प्राशस्त्यं प्रतिपादितम्, अतः तत्तु अस्माभिः कर्तव्यमेव। यज्ञ याग अग्निहोत्र नित्य नैमित्तिक प्रायश्चित्त संध्या वंदनादि ये सबके लिए इतना बोला है। एतावत् उपपादितम्, एतावत् प्राशस्त्यम् उपपादितम्, एतावत् प्राधान्यं प्रतिपादितम्। प्राधान्यस्य प्रतिपादनादेव हेतोः तत्कर्मणि वयम् अन्विताः भवामः। अस्माकं पार्श्वे एव विद्यमानाः पोषकाः एवम् अन्ये च विद्वांसः गुरवः मातापितरौ परितः विद्यमानाः भागवताः संध्यावन्दनस्य भगवदाराधनस्य प्राशस्त्यं यदि नोपपादयन्ति तर्हि वयं संध्यायाम् एवं भगवदाराधनादि कार्येषु च अन्विताः एव न भवामः। वयमपि अस्माकीन प्रत्येक कार्ये तत्प्राशस्त्य प्रतिपादनमुखेनैव अन्विताः अन्वयं प्राप्नुमः। अस्माकं पूर्वजाः ज्येष्ठाश्च प्राशस्त्य उपपादयन्ति, अतः संध्यायाम् अन्विताः भवामः, भगवदाराधने अन्विताः भवामः, भगवद्गुणानुसन्धाने अन्विताः भवामः, भगवदुपासने रताः भवामः, शास्त्रादीनाम् अध्ययन अध्यापने च रताः भवामः। अतः प्राशस्त्य प्रतिपादकादि वाक्यमपि यद् वर्तते तत्सर्वमपि यथाकथमपि कार्ये एव अन्वयं प्राप्नुवन्ति, उपासनादिकार्ये एव भगवदनुसन्धान आराधनरूपकार्ये एव, अतः तेषामपि वाक्यानां प्रामाण्यम्। तेषाम् असद्भावे प्राशस्त्यबुद्धिरेव न स्यात्। तानि वाक्यानि न भवन्ति चेत् प्राशस्त्यबुद्धिं न भवति। यतः कर्मणि प्राशस्त्यबुद्धिः यदि न भवति तदानीं कर्मणि अन्वयः न भवति। संध्यायां प्राशस्त्यबुद्धिः उदेति, अतः एव संध्यायां रतः भवामः। यथा प्राणायामादिषु प्राशस्त्यबुद्धिः उत्पन्ना, अतः प्राणायामे अन्विताः भवामः। योगासने सूर्यनमस्कारे सर्वत्रापि प्राशस्त्यबुद्धिरुदेति चेदेव वयं तस्मिन् अन्विताः भवामः। अन्यथा केवलं दिनद्वयं वा एकं दिनं वा मातापितॄणां गुरूणां च आग्रहः अभूत् इत्येवं रूपेण कृत्वा विरताः भवामः। अतः प्राशस्त्यबुद्ध्यर्थं गुणसद्भावमेव बोधयतीति अनयैव दिशा सर्वे मंत्रार्थवादावगताः अर्थाः सिद्धाः। मंत्रार्थवादावगताः सर्वेपि एवं रूपेणैव सिद्धाः। अतः तद्वदेव
उपासनविशेषणस्य उपास्यविशेषणस्य प्रतिपादक वाक्यानामपि एतेषां सर्वेषामपि प्रामाण्यम् अङ्गीकर्तव्यम् इत्यभिप्रायः। तदग्रे यद्यपि तुष्यतु न्यायेन सः उक्तः तथापि कार्यान्वितत्वेन रूपेणैव इत्युक्त्वा कार्यस्य लक्षणं प्रोक्तं खलु तस्य खण्डनपुरस्सरम् अपि उपपादनं कृत्वा दर्शयन्ति। तत् अग्रिमे वर्गे आलोकयामः। श्रीमते रामानुजाय नमः। एकवारं पारायणं कुर्वन्तु। The recording has been stopped. अपि च कार्यात्